त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधम् त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखैः बिल्वपत्रैश्च, अच्छिद्रैः कोमलैः शुभैः तव करिष्यामि एकबिल्वं शिवार्पणं <laughs> <laughs> कोटिकन्यामहादानं तिलपर्वतकोटयः కాంచనం ఏక శైల ఏకబిల్వం శివాశీక్షేత్ర నివాసం కాళభైరవ దర్శనం ప్రయాగే మాధవం ఏక బిల్వం శివార్పణం ఇందువారే వ్రతం స్థితి నిరాహారో మహేశ్వర नक्तं हौष्यामि देवेश एकबिल्बं शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तथा तटाकादि च सन्तानं एकबिल्वं शिवार्पणम् अखण्डबिल्बपत्रञ्च आयुतं शिवपूजनं कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपनसर्वाङ्गम् एकबिल्वं शिवार्पणम् साधग्रामेषु विप्राणां तटाकं दशकूपयो यज्ञकोटिसहस्रस्य एकबिल्वं सिवार्पणम् दन्ति कोटिसहस्रेषु अश्वमेधशतक्रतौ कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् बिल्वानां दर्शनं पुण्यम् स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिवं सिवार्पणम् सहस्रवेद पाठेषु ब्रह्मस्थापनमुच्यते अनेकव्रतकोटीना एकबीवं शिवार्पणम् अन्नदानसहस्रेषु सहस्रोपनयनं तथा अनेकजन्म